संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां हार्दं स्वागतम्। अहं सतीशः केएस् श्री लाल् बहादुर शास्त्री राष्ट्रीयसंस्कृतविद्यापीठे अद्वैतवेदान्तविभागे सहायकाचार्यः अस्मि। वयं वेदान्तसारग्रन्थं पठामः। पूर्वेषु पाठेषु अस्माभिः वेदान्तसारस्य मङ्गलाचरणमधीतम्, अनुबन्धचतुष्टयम्, एवमेव अध्यारोपः, जगत्कारणं यः ईश्वरः तस्य जगत्कर्तृत्वं कीदृशम् इत्यादिकं सर्वम् अधीतम्। प्रकृते अस्मिन् चतुर्थे पाठे वयं सृष्टिप्रक्रियां ज्ञास्यामः। एवमेव अध्यारोपः कथं भवति, आत्मनि कीदृशः अध्यारोपः भवति इति वयं ज्ञास्यामः। तथैव अध्यारोपस्य अनन्तरम् अस्य अपवादः कथं भवति, अपवादो नाम कः भवति, अपवादकारणीभूतम् अपवादस्य यत् कारणं, यत् साधनं, जगद्विभ्रमस्य अपवादस्य यत् साधनं महावाक्यं तत् किम् इत्यादिकं सर्वं वयं ज्ञास्यामः। प्रकृते वयं तत्स्वरूपे ब्रह्मणि परमात्मनि प्रपञ्चस्य अध्यारोपः कथं भवति इति वयं जानीमः। इत्युक्तौ आदौ वयं सृष्टिप्रक्रियां पठामः। अद्वैतवेदान्तरीत्या सृष्टिप्रक्रियायाः आरम्भः भवति परमेश्वरात्। माया विशिष्टः यः भवति परमात्मा, तस्मात् आकाशादिक्रमेण पञ्चभूतानां सृष्टिः प्रथमं भवति। तैत्तरीयोपनिषदि तस्माद्वा एतस्मात् आत्मन आकाशः सम्भूतः, आकाशाद् वायुः, वायोः अग्निः, अग्नेरापः, अद्भ्यः पृथिवी इति सृष्टिप्रक्रियायाः क्रमः प्रदर्शितः। इत्युक्तौ परमात्मा आदौ आकाशं सृजति। वयं जानीमः, इतः पूर्वस्मिन्नेव पाठे जगत्कर्तृत्वविषये यदा वदामः तदानीम् अस्माभिः ज्ञातं तादृशसङ्कल्पवान् ईश्वरः प्रथमं भवेत्। तत्र प्रमाणम् अस्माभिः प्रदर्शितं, तदैक्षत बहुस्यां प्रजायेय इत्यादि श्रुतयः। इत्युक्तौ आरम्भे अहम् इदं प्रपञ्चं सृजामि इति आदौ सङ्कल्पः अपेक्षितः, दर्शनम् अपेक्षितम्, ईक्षणम् अपेक्षितं। तदनु तादृशसृष्ट्यनुकूलसामग्रीणां ज्ञानमपेक्षितं। प्रकृते तु प्रपञ्चस्य स्वरूपं बुद्धौ प्रथमम् आकलनं भवति। यथा कश्चन कुम्भकारः घटम् उत्पादयितुं प्रवर्तते, तदानीं तस्य बुद्धौ प्रथमं घटस्य आकारः, घटस्य किं स्वरूपम् इति बुद्धौ आकलयति सः। एवमेव परमात्मापि प्रपञ्चं बुद्धौ आकलय्य सृजति। ततः परं चिकीर्षा भवति, ततः परं तस्य कृतिः भवति इति वदामः। किन्तु एतत् सर्वमपि लीलावत् भवति परमात्मनः। यथा हसितवत् स्मितवत् अस्य प्रपञ्चस्य सृष्टिः भवति। वस्तुतस्तु अद्वैतवेदान्तरीत्या परमात्मा निरुपाधिकः, निर्गुणः, असङ्गः, एकमेवाद्वितीयं। तर्हि तस्य कथं स्रष्टृत्वं सम्भवति इति शङ्का भवत्येव। तत्र अस्माभिः इदं ज्ञातव्यम्, अस्माकं दर्शने माया परमात्मनः सहकारिकारणत्वेन स्वीक्रियते, तथा च मायोपहितः सः ईश्वरः प्रपञ्चं सृजति। तथा च आदौ परमात्मा ब्रह्म आकाशं सृजति। आकाशस्य गुणः भवति शब्दः। नैयायिकाः अपि वदन्ति शब्दगुणकम् आकाशम् इति। इदानीं किं भवति, आकाशाद् वायुः इति श्रुतिः। तथा च किं भवति, आकाशरूपापन्नं ब्रह्म वायुं सृजति इति स्वीक्रियते। इत्युक्तौ वस्तुतस्तु वायोः सृष्टिः आकाशाद् भवति, किन्तु सर्वकारणं ब्रह्म इति कृत्वा
आकाशरूपेणापि अवस्थितं ब्रह्मैव। अतः आकाशस्वरूपेण अवस्थितं ब्रह्म वायुं सृजति। तर्हि कारणगुणं कार्ये अनुगच्छति इति न्यायेन कारणस्य आकाशस्य गुणः शब्दः कार्ये वायौ अपि प्रविशति। तथा च वायोः स्वकीयः गुणः भवति स्पर्शः, पूर्वस्य आकाशस्य कारणस्य गुणः यः अनुवृत्तः सः शब्दः, एवञ्च आकाशाज्जाते वायौ शब्दः स्पर्शश्च गुणद्वयं भवति। ततः परं तेजः। अत्रापि तेजः वायोः सकाशात् उत्पद्यते इति कृत्वा तेजसः यः स्वकीयः गुणः रूपं तत्तु भवति, तेन सह शब्दस्पर्शौ अपि भवतः। तथा च तेजसः गुणत्रयं भवति, शब्दः स्पर्शः रूपं चेति। ततः परम् अपां सृष्टिः भवति तेजसः सकाशात्। तासु अप्सु शब्दस्पर्शरूपरसाः गुणाः भवन्ति। एवमेव अद्भ्यः जाता पृथिवी, तस्यां पृथिव्यां शब्दस्पर्शरूपरसगन्धाः पञ्चगुणाः भवन्ति। वस्तुतस्तु नैयायिकादिषु शब्दगुणकमाकाशम् इत्यादि न्यायेन शब्दः केवलम् आकाशस्य गुणः, किन्तु अस्माभिः अद्वैतवेदान्तिभिः अन्येषु भूतेषु एते गुणाः स्वीक्रियन्ते। शब्दस्पर्शादयः अन्यत्रापि स्वीक्रियन्ते। एतानि आकाश, वायु, तेज, अप्, पृथिवी रूपाणि पञ्चमहाभूतानि वस्तुतः अपञ्चीकृतानि भवन्ति। यद्यपि वयं वदामः परमात्मसकाशात् उत्पन्नानि इति, तथापि परमात्मनः विवृतानि एतानि अपि तु मायायाः परिणामभूतानि भवन्ति। माया च भवति त्रिगुणात्मिका, सत्त्वरजस्तमो गुणात्मिका। तत्र अस्माभिः दृष्टान्तः दत्तः। अजामेकां लोहितशुक्लकृष्णाम् इत्यादि उदाहरणेन मायायाः त्रिगुणात्मकत्वं स्वीक्रियते। अतः तस्याः मायायाः परिणामभूतानि इमानि पञ्चमहाभूतानि इति धिया एतान्यपि अपञ्चीकृतानि पञ्चमहाभूतानि त्रिगुणात्मकान्येव भवन्ति। इतः परम् अग्रे सृष्टिः कथं भवति इति वयं जानीमः। आकाश, वायु इत्यादीनां सृष्टिस्तु जाता, तेषां पञ्चमहाभूतानां त्रिगुणात्मकत्वमपि अस्माभिः ज्ञातम्। इदानीं प्रत्येकं भूतं सत्त्वगुणोपेतं सत् एकमेकम् इन्द्रियं सृजति। तथा हि आकाशः सत्त्वगुणोपेतः, शुद्धसत्त्वगुणोपेतः आकाशः श्रोत्रेन्द्रियं सृजति। एवमेव वायुः शुद्धसत्त्वगुणोपेतः वायुः त्वगिन्द्रियं सृजति। एवमेव तेजः शुद्धसत्त्वगुणोपेतं तेजः रूपविषयकं चक्षुरिन्द्रियं सृजति। एवमेव जलं सत्त्वगुणोपेतं रसनेन्द्रियं जनयति, पृथिवी घ्राणेन्द्रियं सृजति। आहत्य पञ्चज्ञानेन्द्रियाणि उत्पन्नानि भवन्ति। कुतः इत्युक्तौ सत्त्वगुणोपेतं यद्भवति इत्युक्तौ सत्त्वगुणकार्यं ज्ञानं भवति। तस्मादेव सत्त्वगुणादेव एतेभ्यः भूतेभ्यः सत्त्वगुणोपेतेभ्यः एव एकमेकं ज्ञानेन्द्रियम् उत्पद्यते। सर्वाणि इमानि भूतानि यदा सत्त्वगुणोपेतानि भवन्ति तदा एतानि भूतानि अन्तःकरणं सामान्येन्द्रियं करणेन्द्रियं जनयन्ति। मनः इति भवति। इदञ्च अन्तःकरणं चतुर्विधं भवति। मनः, बुद्धिः, अहङ्कारः, चित्तम् इति। तथा च चतुर्विधम् इदम् अन्तःकरणं मिलितेभ्यः एव अपञ्चीकृतभूतेभ्यः सत्त्वगुणोपेतेभ्यः जातम् इति वयम् इदानीं जानीमः। एतेषाम् इन्द्रियाणां सर्वेषां ज्ञानेन्द्रियाणाम् अधिष्ठात्रदेवताः भवन्ति। अभिमानिदेवताः अधिष्ठात्रदेवताः इति वदामः। श्रोत्रेन्द्रियस्य दिशः अधिष्ठात्रदेवताः, त्वगिन्द्रियस्य वायुः, चक्षुरिन्द्रियस्य सूर्यः, रसनेन्द्रियस्य वरुणः, घ्राणेन्द्रियस्य अश्विनौ च अधिष्ठात्रदेवताः।
अन्तःकरणं चतुर्विधम् इति अस्माभिः उक्तं। चतुर्विधस्यापि अन्तःकरणस्य चत्वारः देवताविशेषाः अधिष्ठातारः भवन्ति। यथा मनसः चन्द्रः अधिष्ठातृदेवता, बुद्धेः चतुर्मुखब्रह्मा, अहङ्कारस्य च शङ्करः, चित्तस्य च विष्णुः अधिष्ठातृदेवताः भवन्ति। यथा अस्माभिः इदानीं ज्ञातं प्रत्येकं भूतं सत्त्वगुणोपेतं सत् ज्ञानेन्द्रियम् उत्पादयति, तथैव प्रत्येकं भूतं रजोगुणोपेतं सत् एकैकं कर्मेन्द्रियम् उत्पादयति। तद्यथा रजोगुणोपेतात् आकाशात् वागीन्द्रियं जायते, रजोगुणोपेतात् वायोः पाणीन्द्रियं, रजोगुणोपेतात् तेजसः पादेन्द्रियं, रजोगुणोपेतात् जलात् पायवीन्द्रियं, रजोगुणोपेतायाः पृथिव्याः उपस्थेन्द्रियं च जायन्ते। तेषामपि कर्मेन्द्रियाणाम् अधिष्ठातृदेवताः भवन्ति। यथा वागीन्द्रियस्य वह्निः, पाणीन्द्रियस्य इन्द्रः, पादेन्द्रियस्य विष्णुः, पायु इन्द्रियस्य मृत्युः, एवम् उपस्थेन्द्रियस्य प्रजापतिः अधिष्ठातृदेवताः भवन्ति। पूर्वमस्माभिः ज्ञातं मिलितेभ्यः अपञ्चीकृतपञ्चमहाभूतेभ्यः सत्त्वगुणोपेतेभ्यः चतुर्विधम् अन्तःकरणं जायते। एकमन्तःकरणं चतुर्विधं, तद्वदेव मिलितेभ्यः एतेभ्यः पञ्चमहाभूतेभ्यः अपञ्चीकृतेभ्यः रजोगुणोपेतेभ्यः प्राणः उत्पद्यते। अयञ्च प्राणः पञ्चविधः, प्राणः अपानः व्यानः उदानः समानः चेति। तत्र प्रागमनवान् वायुः प्राणः नासाग्रवर्ती, अर्वागमनवान् अपानः पायुवादिस्थानवर्ती, विश्वगमनवान् व्यानः अखिलशरीरवर्ती, ऊर्ध्वगमनवान् उत्क्रमणवान् वायुः उदानः कंठस्थानवर्ती, अशित पीत अन्नादि समीकरणकरः समानः नाभिस्थानवर्ती। तदुक्तं हृदि प्राणो गुदे पानः समानो नाभिसंस्थितः, उदानः कंठदेशस्थः व्यानः सर्वशरीरगः इति। एते पञ्चप्राणाः प्राणापानादयः इदानीम् अस्माभिः ज्ञाताः। एतेषाम् अतिरिक्तरूपेणापि पञ्चवायवः भवन्ति इति केचन स्वीकुर्वन्ति। ते च नाग, कूर्म, कृकल, देवदत्त, धनञ्जयः इति ते वदन्ति। तेषामपि भिन्नभिन्नकार्याणि विहितानि सन्ति। तानि यथा नागः उद्गिरणकरः, कूर्मः उन्मीलनकरः, कृकलः क्षुत्करः, देवदत्तः जृम्भणकरः, धनञ्जयः पोषणकरः। वस्तुतस्तु एतेषाम् अतिरिक्तानां पञ्चप्राणानामपि पूर्वोक्तेषु प्राणादिषु अन्तर्भावः भवितुमर्हति। तस्मात् पञ्च एव प्राणाः। तथा च अस्माभिः एतावता पञ्चज्ञानेन्द्रियाणि ज्ञातानि, पञ्चमहाभूतेभ्यः उत्पन्नानि, एवमेव पञ्चमहाभूतेभ्यः उत्पन्नानि पञ्चकर्मेन्द्रियाणि, एवमेव पञ्चप्राणाः, चतुर्विधम् अन्तःकरणम् इति सर्वम् एतत्सर्वं मिलित्वा सूक्ष्मशरीरम् इति कथ्यते। अस्मिन् सूक्ष्मशरीरे प्राणादिपञ्चकं यत् कर्मेन्द्रियसहितं भवति, अस्य संज्ञा भवति प्राणमयकोशः इति। इदं सूक्ष्मशरीरं समष्टिव्यष्टिरूपेण अस्माभिः ज्ञातुं शक्यते। यथा सकलजीवानां यानि सूक्ष्मशरीराणि भवन्ति, तेषां समष्टिदृष्ट्या अस्माभिः यदा ज्ञायते, इयञ्च या समष्टिः सकलसूक्ष्मशरीराणां भवति, सा स्थूलप्रपञ्चस्य लयस्थानं भवति। इदमेव सूक्ष्मशरीरं यदा भिन्नभिन्नजीवगतं यदा अवलोकयामः, तदानीं व्यष्टिः इति वयं वदामः। एतत् व्यष्टिसूक्ष्मशरीर अवच्छिन्नं चैतन्यम् अथवा तदुपहितं चैतन्यं तैजसः इत्युच्यते। इदञ्च सूक्ष्मशरीरं यद् व्यष्टिरूपेण वर्तते, इदं स्थूलशरीरस्य लयस्थानं भवति। इदं सूक्ष्मशरीरं लिङ्गशरीरम् इत्यपि कथ्यते। इदं सूक्ष्मशरीरम् अथवा लिङ्गशरीरं मोक्षपर्यन्तं तिष्ठति। एतत् शरीरात् शरीरान्तरग्रहणे लोकान्तरग्रहणे वा लोकान्तरयात्रायां वा इदम् एव शरीरम् उपयुज्यते। तत्र गत्वा इदं शरीरं स्थूलशरीरं स्वीकृत्य तदीयान् पुण्यपापजन्यान् भोगान् अनुभवति। एतावता अस्माभिः पञ्चमहाभूतानां सत्त्वगुणोपेतानां किं कार्यं भवति, एतेषामेव पञ्चमहाभूतानां
रजोगुणोपेतानां किं कार्यं भवति इति ज्ञातम्। इदानीं तमोगुणोपेतानाम् एतेषां पञ्चमहाभूतानां किं कार्यम् इति जानीमः। वस्तुतस्तु तमोगुणोपेतेभ्यः पञ्चमहाभूतेभ्यः पञ्चीकरणं जायते इति वदामः। एतावत्पर्यन्तम् एतानि भूतानि अपञ्चीकृतानि आसन्, तमोगुणोपेतेभ्यः एतेभ्यः पञ्चीकरणं जायते। इदानीं वयं किं नाम पञ्चीकरणम् इति पठामः। पञ्चीकरणं नाम आकाशादीनां पञ्चमहाभूतानां परस्परं सम्मेलनम् इत्यर्थः। तत् कथं भवति इत्युक्तौ एका इयं प्रक्रिया कल्प्यते। आदौ प्रत्येकं भूतं द्विधा विभज्यते। इत्युक्तौ प्रथमम् आकाशस्य द्वेधा विभागः, एवमेव वायोः, एवमेव तेजसः, जलस्य, पृथिव्याः। एवञ्च पञ्चभूतानां द्विधा विभागः इदानीं कृतः। इदानीं यथा आकाशस्य द्विधा भागः कृतः, तत्र एकः भागः पुनः चतुर्धा क्रियते। इत्युक्तौ एकः अर्धभागः तथैव तिष्ठति, अपरः अर्धभागः चतुर्धा विभक्तः, तस्य चत्वारः भागाः कृताः। एवमेव वायोः एकस्य अर्धभागस्य चत्वारः अवान्तरभागाः जाताः, तेजसः अपि चत्वारः अर्धभागस्य चत्वारः भागाः, जलस्य, पृथिव्याश्च। इदानीम् आकाशस्य यः अर्धभागः सम्पूर्णः तिष्ठति सः तथैव वर्तते, यः भागः चतुर्धा विभक्तः सः पृथक् क्रियते। अस्मिन् भागे यः अर्धभागः सम्पूर्णः अवतिष्ठते तेन सह प्रत्येकं भूतात् एक अंशः आगच्छति। इत्युक्तौ इदानीम् आकाशः अत्र वर्तते, आकाशस्य अर्धभागः अत्र भवति, एतेन सह वायोः अर्धभागे यः चत्वारः भागाः कृताः ततः एकः भागः, एवमेव तेजसः एकः भागः, एवमेव जलस्य, एवमेव पृथिव्याः चत्वारः मिलित्वा भागाः अन्यभूतानां भागाः आगताः। ते चत्वारः भागाः मिलित्वा अर्धभागः भवति। पूर्वम् आकाशस्यैव यः अर्धभागः अवशिष्टः सः एवं मिलित्वा एकं सम्पूर्णं भूतम् इदानीं भवति। अस्मिन् आकाशे इदानीं पश्यामः, अर्धभागः आकाशं, पुनरर्धभागे चत्वारि भूतानि समप्रमाणानि भवन्ति। एवमेव वायौ, एवमेव तेजसि, एवमेव जले, एवमेव पृथिव्याम्। एवं रूपेण यत् मेलनम् अस्य पञ्चीकरणम् इति नाम भवति। पञ्चदश्याम् अपि विद्यारण्यैः उक्तं, द्विधा विधाय चैकेकं, चतुर्धा प्रथमं पुनः, स्वस्व इतर द्वितीयांशैः योजनात् पञ्च पञ्च ते इति। इदानीं पश्यामः, आकाशः इति चिन्तयामः। आकाशे आकाशोऽपि वर्तते, अन्यानि भूतानि अपि वर्तन्ते, वायौ अपि एवमेव, तेजसि अपि एवमेव, जले, पृथिव्यां। तर्हि इदानीं शब्दप्रयोगः कथं क्रियते? अयम् आकाशः इति कथं स्यात्? अत्र यतोहि पृथिवी अपि वर्तते, पृथिवी एव कुतो न स्यात् इयम्? अतः तदर्थं समाधानमुच्यते, यत्र यस्य भूतस्य आधिक्यं भवति तस्य तच्छब्देन व्यवहारः। अस्मिन् आकाशे आकाशस्य अर्धभागः, अन्येषां भूतानामपि भागाः सन्ति, किन्तु आधिक्यं कस्य अस्ति? यस्य अर्धभागः सम्पूर्णः अस्ति तस्य आधिक्यं। तस्मात् अयम् आकाशः इति व्यवह्रियते। एवमेव वायुः, एवमेव तेजः, जलं, पृथिवी च। तदुक्तं ब्रह्मसूत्रे, वैशेष्यात्तु तद्वादस्तद्वादः इति। अस्यां पञ्चीकरणप्रक्रियायां मतभेदाः भवन्ति। यथा वाचस्पतिमिश्राणां, भामतीकाराणां
त्रिवृत्करणपक्षे आग्रहः भवति, अन्येषाम् आचार्याणां पञ्चीकरणपक्षे आग्रहः भवति। इत्युक्तौ छान्दोग्योपनिषदि तासां त्रिवृतम् एकैकां करवाणि इति श्रुतिः श्रूयते। इत्युक्तौ तत् अनया श्रुत्या त्रिवृत्करणमेव प्रसिद्धं भवति। प्रकृते तु पञ्चीकरणम् अस्माभिः व्यवस्थाप्यते, तत्र मतभेदः भवति। अत्र त्रिवृत्करणमेव भवेत्, तत्र युक्तयः भवन्ति, श्रुतिः भवति इति वाचस्पतिमिश्रः वदन्ति। अन्ये तु तस्य निरासं कुर्वन्ति। वयम् अधिकं तत्र चर्चां न कुर्मः। एवं मतभेदः अस्ति इति केवलं वयं जानीमः। एतावत्पर्यन्तम् अस्माभिः पञ्चीकरणं ज्ञातं। तत्पूर्वम् अस्माभिः सूक्ष्मशरीरविषये किञ्चित् ज्ञातम्। इदानीं स्थूलशरीरविषये किञ्चित् जानीमः। स्थूलशरीरं यत् एतेभ्यः पञ्चीकृतभूतेभ्यः जायते तत् चतुर्विधं भवति। जरायुज, अण्डज, उद्भिज्ज, स्वेदज इति ते चतुर्विधाः स्थूलशरीरविशेषाः भवन्ति। जरायुजानि जरायुभ्यः जातानि मनुष्यपश्वादीनि शरीराणि, अण्डजानि अण्डेभ्यः जातानि पक्षिपन्नगादीनि, स्वेदजानि स्वेदात् जातानि यूकमशकादीनि, उद्भिज्जानि च भूमिमुद्भिज्य जातानि वृक्षादीनि। एतेभ्यः पञ्चीकृतेभ्यः भूतेभ्यः मिलितेभ्यः 14 भुवनात्मकं ब्रह्माण्डं जायते। ते 14 लोकाः के भवन्ति इत्युक्तौ तत्र अधोलोकाः भवन्ति अतल, वितल, सुतल, तलातल, रसातल, महातल, पातालाख्याः। एवं उपरि विद्यमानाः लोकाः ऊर्ध्वलोकाः ये भवन्ति ते च भूः, भुवः, सुवः, महः, जनः, तपः, सत्यम् इति। एवञ्च 14 लोकाः मिलित्वा इदं ब्रह्माण्डं भवति। इदानीम् उपनिषत्सु या इयं सृष्टिप्रक्रिया निरूपिता तस्या किं प्रयोजनं स्यात् तद्विषये विचारयामः। तत्र सृष्टिप्रक्रियायाः निरूपणं वस्तुतस्तु परमात्मनः अवबोधनार्थमेव। इत्युक्तौ एतादृशसृष्टिकारणं तद्ब्रह्म जन्माद्यस्य यतः इत्यवबोधनार्थमेव इयं सृष्टिप्रक्रिया निरूप्यते। वस्तुतस्तु ज्ञायमाने न च सृष्टिः न च द्वैतं। माण्डुक्यकारिकायां तत्र उच्यते मृल्लोः विस्फुलिङ्गाद्यैः सृष्टिर्या चोदिता अन्यथा उपायः सोऽवताराय नास्ति भेदः कथञ्चन इति। एतावता अस्माभिः या सृष्टिप्रक्रिया ज्ञाता सा वस्तुतः तत्त्वमसीति महावाक्ये तच्छब्दस्य यः वाच्यार्थः परमात्मा तद्विषये ज्ञातुम् उपकरोति इति। इदानीं तत्र अध्यारोपः अस्माभिः ज्ञायते। त्वं शब्दार्थे तत्त्वमसीत्यत्र यः त्वं शब्दः वर्तते तस्य वाच्यार्थः जीवात्मा। तादृशजीवात्मविषये ये ये भ्रमाः ये ये आरोपाः भवन्ति दार्शनिकानां तद्वयं किञ्चिदिव विचारयामः। तत्र अस्माकम् अनुभवः भवति अहं स्थूलः अहं कृशः इति। एतदनुभवानुसारेण चार्वाकाः वदन्ति शरीरमेव आत्मा इति। तत्रैव केचन अहं पश्यामि इति अनुभवबलात् इन्द्रियम् आत्मा इति वदन्ति। तत्रैव केचन अहं सङ्कल्पयामि अहं विकल्पयामि इत्यनुभववशात् सङ्कल्पविकल्पात्मकम् अन्तःकरणमात्मा इति वदन्ति। अपि च अहं बुभुक्षितः अहं पिपासितः इत्यादि अनुभववशात् पिपासावान् अशनायावान् इति अनुभववशात् तादृशकारणं यः प्राणः भवति स एव आत्मा इत्यपि केचन वदन्ति। अन्येपि दार्शनिकाः भवन्ति असदेव आत्मा शून्यमात्मा इति वदन्ति। सुषुप्तौ कस्यापि बोधः न भवति न किञ्चिदवेदिशम् इति प्रतीतिः भवति। तत्प्रतीत्यनुसारेण शून्यमात्मा इत्यपि वदन्ति। केचन ज्ञान अधिकरणमात्मा वस्तुतस्तु ज्ञानं न अज्ञानम् इति वदन्ति। केचन अज्ञान उपहितः आत्मा इति वदन्ति। एवं रूपेण प्रत्यगात्मनि बहवः आरोपाः अध्यारोपाः भवन्ति। अयं च विषयः त्वं शब्दार्थे अस्माभिः निरूपितः। वस्तुतस्तु किं भवति? अस्थूलमननु अह्रस्वमदीर्घं
इत्यादि श्रुतिभिः तत्र असङ्गो ह्ययं पुरुषः इत्यादि श्रुतिभिः अचक्षुश्रोत्रं तदपाणिपादम् इत्यादिभिश्च परमात्मा यः तादृश एव अयं जीवात्मा इति वस्तुतः अस्माभिः ज्ञातव्यम्। इदानीं किं भवति, सर्वज्ञः सर्वजगत्कारणः भवति परमात्मा इति तच्छब्दार्थः ज्ञातः। अस्माकम् अनुभववशादेव किञ्चिज्ञः किञ्चित् कर्ता अयं जीवः त्वं शब्दवाच्यः इति एतावता अस्माभिः ज्ञायते। किन्तु तत्त्वमसि इत्यत्र तु अनयोः अभेदः सूच्यते। कथं तर्हि अभेदः स्यात्? एकस्तु सर्वज्ञादिविशिष्टः परमात्मा, अन्यस्तु किञ्चिज्ञत्वादिविशिष्टः चेतनः जीवः। अनयोः कथम् अभेदः स्यात्? अयमेव विचारः महावाक्यार्थविचारणवेलायाम् अस्माभिः सम्यक् ज्ञातुं शक्यते। तत्र प्रथमम् इदानीं वयं महावाक्यं किम् इति जानीमः। तत्पूर्वं किञ्चिदिव अपवादः कः इत्यपि जानीमः। पूर्वमस्माभिः अध्यारोपः अवगतः। अध्यारोपितस्य वस्तुनः वस्तुस्वरूपावबोधनानन्तरं तद्वस्तुव्यतिरेकेण अभावनिश्चयः यः भवति स एव अपवादः इत्युच्यते। अर्थात् कारणव्यतिरेकेण कार्यस्य अभावः, अधिष्ठानव्यतिरेकेण आरोप्यस्य अभावः अयम् अपवादः इति उच्यते। तदनन्यत्वम् आरम्भणशब्दादिभ्यः इत्यादि सूत्रेषु अयं विचारः सम्यक्तया ब्रह्मसूत्रे निरूपितः। इदानीं वयं महावाक्यं किम् इति पठामः। अखण्डार्थबोधकं वाक्यं महावाक्यम् इत्युच्यते। इत्युक्तौ संसर्गासङ्गि सम्यग्धि हेतुताया गिराम्यम् उक्ताखण्डार्थता यद्वा तत्प्रातिपदिकार्थता इति वार्तिककाराः सुरेश्वराचार्याः। इत्युक्तौ यत्र जीवब्रह्मणोः अभेदबोधकं वाक्यं यत् भवति तदेव महावाक्यम् इति वयं कथयामः। एकं तत्र उदाहरणं भवति तत्त्वमसि इति। एवं वस्तुतस्तु बहूनि वाक्यानि महावाक्यत्वेन स्वीकर्तुं शक्यन्ते। तथापि 4 महावाक्यानि वेदान्ते प्रसिद्धानि भवन्ति। तानि प्रज्ञानं ब्रह्म, अयमात्मा ब्रह्म, तत्त्वमसि, सर्वं खल्विदं ब्रह्म इति। वयम् एकं वाक्यमादाय किञ्चित् विचारं कुर्मः। तत्त्वमसि इति एकं वाक्यम् अस्माभिः पूर्वमेव ज्ञातं। तच्छब्दार्थः परमात्मा, त्वं शब्दार्थः जीवात्मा। अनयोः अत्यन्तं विरोधः भवति। कथं तर्हि तत्त्वम् असि इति अभेदबोधकं वाक्यम् अनयोः अभेदं बोधयति इति? तत्र अस्माभिः जहदजहल्लक्षणा स्वीक्रियते। यत्र वाच्यार्थस्य एतादृशरूपेण बाधः भवति, अस्य वाक्यस्य च प्रामाण्यमपि वर्तते, तत्र वयं लक्षणां स्वीकुर्मः। प्रकृते वयं जहदजहल्लक्षणां स्वीकुर्मः। भागत्यागलक्षणा इत्यपि अस्याः लक्षणायाः नामान्तरं। तत्र किं भवति? तच्छब्दार्थः यः भवति सर्वज्ञः परमात्मा, तत्र सर्वज्ञत्वविशेषणम् अस्माभिः त्यज्यते। सर्वज्ञत्वविशिष्टं चैतन्यं परमात्मा, तर्हि सर्वज्ञत्वादिविशेषणम् अस्माभिः त्यज्यते। केवलं चैतन्यं स्वीक्रियते। एवमेव किञ्चिज्ञत्वादिविशिष्टं यत् चैतन्यं भवति स जीवात्मा, तत्रापि विशेषणं किञ्चिज्ञत्वादिकं त्यज्यते। अनयोः विशेष्ययोरेव चैतन्ययोः अभेदः वस्तुतः भवति। तस्मात् तत्त्वमसि इति महावाक्ये अखण्डरूपेण चैतन्यस्य अभेदः अस्माभिः बुध्यते। अयमेव महावाक्यार्थः इत्युच्यते। तत्र अग्रिमेषु तत्र उद्ग्रन्थेषु विचाराः भिन्नभिन्नाः भवन्ति। तत्र सामानाधिकरण्यं भवति इति वदन्ति। सामानाधिकरण्यं चतुर्विधं भवति। अध्यासे, बाधायाम्, एवं विशेषणविशेष्यभावे, अभेदे, एवं तत्र विचाराः भवन्ति। तत्र अभेदे सामानाधिकरण्यम् इति पक्षे अस्माभिः इदानीम् एवं विचारः प्रकटितः। अत्र कश्चन विशेषः। प्रकृतग्रन्थे तथा विचारः नास्ति, तथापि ज्ञातव्योऽयं विषयः इति धिया वेदान्तपरिभाषाकाराणाम् एकम् अभिमतम् अत्र उपस्थातुम् इच्छामि। वेदान्तपरिभाषाकाराः धर्मराजाध्वरीन्द्राः, तेषां मते
तत्त्वमसि इत्यत्र जडदजहल्लक्षणा नास्ति। तेषां मते किं भवति, यत्र विशेषणं विशेष्यञ्च वर्तते, विशेषणांशस्य त्यागः विशेष्यांशस्य स्वीकारः, तत्र अजहल्लक्षणा नास्ति इति ते वदन्ति। उदाहरणार्थं घटः नित्यः इति एकं वाक्यं, घटः अनित्यः इति एकं वाक्यं। घटः अनित्यः इत्यत्र घटो नाम घटत्वविशिष्टः सः घटः, अनित्यः इति शब्दः वर्तते। अनित्यत्वेन सह घटत्वविशिष्टघटस्य सम्पूर्णस्य अन्वयो न भवितुमर्हति, यतोहि घटत्वस्य नित्यत्वं स्वीकुर्वन्ति वस्तुतः। अतः घटत्वरूपस्य विशेषणस्य त्यागः भवति, केवलं विशेष्यस्य घटस्य एव तत्र स्वीकारः भवति। तत्र लक्षणा इति व्यवहारः नास्ति। घटः अनित्यः इति समीचीनः एव प्रयोगः, लक्षणा नास्ति। किन्तु यत्र घटः नित्यः इति वक्तव्यं, तत्र किं भवति, घटत्वविशिष्टः घटः नित्यः, तत्र घटत्वांशः नित्येन सह अन्वीयते। घटः अनित्य एव भवति वस्तुतः, तत्र लक्षणा स्वीक्रियते। घटशब्दस्य घटत्वे लक्षणा इति वदन्ति। तर्हि अयं नियमः जातः, यत्र जडदजहल्लक्षणा इति व्यवहारकाले विशेषणविशेषयोर्मध्ये विशेषणांशस्य त्यागः विशेषांशस्य स्वीकारः तत्र न लक्षणा, अपितु यत्र विशेष्यांशस्य त्यागः विशेषणांशस्य स्वीकारः तत्रैव लक्षणाव्यवहारः भवति। प्रकृते किं वर्तते, सर्वज्ञत्वादिविशिष्टं चैतन्यम् इत्यत्र विशेषणम् अस्माभिः त्यक्तं, विशेष्यं चैतन्यम् अस्माभिः स्वीकृतं। किञ्चिज्ञत्वादिविशिष्टं चैतन्यम् इत्यत्र विशेष्यांशः चैतन्यांशः स्वीकृतः, विशेषणं त्यक्तम्। अत्र कुतः लक्षणव्यवहारः इति तेषां मतम्। इदमपि अस्माभिः ज्ञातव्यम् इति धिया अस्माभिः अत्र उपस्थापितम्। इदानीं वेदान्तसारपाठस्य उपसंहारः क्रियते। अस्माभिः एतेषु चतुर्ष्वपि पाठेषु अनुबन्धचतुष्टयं, मङ्गलाचरणं, जगत्कारणत्वं कीदृशं, सृष्टिप्रक्रिया का इत्यादिकम् अस्माभिः ज्ञातं। वस्तुतस्तु सृष्टिप्रक्रिया केवलं परमात्मा अवबोधनार्थं निरूपिता, तत्र किमपि अन्यत् वास्तविकत्वं नास्ति, पारमार्थिकत्वं नास्ति। मुरलोह विस्फुलिङ्गादैः सृष्टिर्या चोदितान्यथा उपायस्ववताराय नास्ति भेदः कथञ्चन इति माण्डुक्यकारिका अस्माभिः उदाहृता। एवमेव अध्यारोपः अपवादश्च ज्ञातः। महावाक्यानां कीदृशं स्वरूपं, महावाक्यार्थः कथम् अस्माभिः अवगन्तव्यः इत्यपि अस्माभिः ज्ञातम्। अनेन वेदान्तशास्त्रस्य मुख्याः विषयाः अस्माभिः ज्ञाताः भवन्ति। एकमेवाद्वितीयं ब्रह्म, तस्यैव ब्रह्मणः इदं जगत् कार्यरूपेण सृज्यते इति अस्माकं भ्रमः भवति। भ्रमकारणं विद्या माया भवति, माया च त्रिगुणात्मिका भवति। ब्रह्मज्ञानेन, ब्रह्मात्मैक्यबोधेन, आत्मनः ज्ञानेन अस्याः मायायाः निवृत्तौ, अविद्यायाः निवृत्तौ स्वात्मसाक्षात्कारः भवति, प्रपञ्चविभ्रमः अपगच्छति इत्यादिकं सर्वम् अद्वैतवेदान्तस्य यः मुख्याः विषयाः एते भवन्ति, तेषाम् अनेन ग्रन्थमाध्यमेन, वेदान्तसारमाध्यमेन अस्माभिः अवगतम्। अतः प्रकृतः अयं वेदान्तसारग्रन्थः अस्माकम् अस्य शास्त्रस्य स्थूलतया अवगमने अत्यन्तमुपकाराय भवति इति सम्यक् अस्माभिः अवगतम् इत्युक्त्वा विरम्यते। धन्यवादः।